ज्रवरारुढ चण्डकोपास्त्रयुता प्रसादनुते मह्यम् चन्द्रघटेति विश्रुता ओ पिण्डजप्रवरारुढा चण्डकोपास्त्रय प्रसादं दयनुते मह्यं चन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरारुढा चन्दकोपास्त्रैर्युता प्रसादं दयनुते मह्यं चन्द्रघटेति विश्रुता ज्रवरुढा चण्डगोपास्त्र प्रैरुता प्रसादननुते महय चिविश्रुता ओिलज्रवराृढा चण्डगोपास्त्र प्रैरुता प्रसादनं तननुते मह्यम् चन्द्रकटेति विश्रुता ण्डजप्रवरारुडा चण्डकोपास्त्रैर्युता प्रसादं तननुते मह्यम् चरन्द्रकटेति विश्रुता प्रवरारुढा चण्डतोपास्त्र प्रसादं प्रसादनुते महयम् चरणे ते वि ॐ पिण्डज प्रवरारूढा चण्डतोपास्त्र प्रसादं तननुते महयम् चन्द्रघटेति विश्रुता पिण्डजप्रवरारुढा चण्डोपास्त्रैलुता प्रसादं तननुते महयं चन्द्रघटेति वि गोपास्त्रैर्युता प्रसादं तयनुते महयम् चण्डगडेति विश्रुता ॐ पिण्डजप्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादं तयनुते महयम् चरन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरारुढा चरन्द प्रसादं तननुते महयम् चनन्द्रघटेति विश्रुता गोपास्त्रैर्युता प्रसादनं तरनुते मह्यम् चन्द्रकटेति विश्रुता ॐ पिण्डदप्रवरारुणा चण्डकोपास्त्रैरुता प्रसादनं तरनुते मह्यम् चरन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरा चण्डकोपास्त्रैर्युता प्रसादनुते महयम् चरन्द्रघटेति वि ृढा चरण्डकोपास्त्रैरुता प्रसादं तननुते महयं चरन्केति विश्रुता ओिलज्रवराृढा चण्डकोपास्त्र कैरुता प्रसादं तननुते मह्यम् चन्द्रकटेति विश्रुता पिण्डजप्रवरारुडा चण्डकोपास्त्रैर्युता प्रसादं तननुते मह्यम् चन्द्रकटेति विश्रुता ॐ पिण्डजप्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादनं तयनुते महयम् चण्ड्रटेति विश्रुता ॐ पिण्डज गोपास्त्रैरुता प्रसादं तननुते महय च विश्रुता ओ पिण्डचत्रवरा चण्डगोपास्त्र प्रैरयुता प्रसादनं तननुते चन्द्रघटेति विश्रुता ण्डजप्रवरारुणा प्रसादं प्रसादनुते महयं चन्द्रघटे ृढा चण्डतोपास्त्र प्रसादं प्रसादनुते महयं चरण्टेति वि श्रुता ॐ पिण्डज्रवरारुढा चरण्डतोपास्त्र प्रसादनं तननुते महयम् चन्द्रघटेति विश्रुता ओ पिण्डजत्रवरारुढ चन्द्रगोपास्त्रयुता प्रसादनं तननुते महयम् चन्द्रकटेति विश्रुता ृढा चण्डकोपास्त्रैर्युता प्रसादं दयनुते मह्यम् चरण्डगेति विश्रुता ॐ पिण्डद्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादं तननुते महयं चनन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरारुढा चरण्डकोपास्त्रैर्युता प्रसादं तननुते महयं चनन्द्रघटेति विश्रुता चञ्चण्डकोपास्त्रैरुता प्रसादं तननुते मह्यम् चण्डेति विश्रुता ॐ पिण्डचप्रवरारुडा च चण्डकोपास्त्रैरुता प्रसादं तननुते मह्यम् चरन्द्रटेति विश्रुता ॐ पिण्डदप्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादनं तननुते महयम् चरनति विश्रुता रूढा चण्डकोपास्त्रकैर्युता गोपास्त्रैरुता प्रसादं तननुते महयं चन्द्रघटेति विश्रुता ओ पिण्डज्रवरारूढ च चण्डकोपास्त्रक्रैरुता प्रसादं तननुते मह्यम् चन्द्रकटेति विश्रुता पिण्डजप्रवरारुडा च चण्डकोपास्त्रप्रेर्युता प्रसादनं दननुते महयं, चन्द्रकटेति विश्रुता पिण्डजप्रवरारृढ चण्डकोपास्त्रगैर्युता प्रसादकन्तरनुते महयम् चरण् गटेति वि श्रुता ॐ पिण्डज प्रवरारूढा गोपास्त्रैरुता प्रसादनं तननुते महयम् चन्द्रगटेति विश्रुता ओिण्डज्रवरा चण्डगोपास्त्र क्रैरुता प्रसादं तननुते महयम् चन्द्रकटेति विश्रुता ॐ पिण्डजप्रवरारुणा प्रसादं प्रसादनुते मह्यं चन्द्रकटे ृढा चण्डकोपास्त्र गैर्युता प्रसादन्त चरण् गटेते वि ॐ पिण्डज प्रवरारुढा चरण्डकोपास्त्र प्रसादनं तननुते महयम् चन्द्रघटेति विश्रुता ओजप्रवरारुढा चोपास्त्रयुता प्रसादनं तननुते महयम् चन्द्रघटेति वि प्रवरारुढा चण्डकोपास्त्रैर्युता प्रसादनुते मह्यं चरण्डगेति विश्रुता ॐ पिण्डज प्रवरारुढा चण्डकोपास्त्रैर्युता प्रसादं तननुते महयम् चनन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरारूढा चन्द्रोपात्रयुता प्रसादनं तननुते महयम् च ृढा चण्डकोपास्त्रयुता प्रसादननुते चेति विश्रुता ॐ पिण्डजप्रवरारुढा च प्रसादं तयनुते मह्यं चरेति विश्रुता ॐ पिण्डदप्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादं तयनुते मह्यं चरन्द्रघटेति वि ृढा चण्डगोपास्त्र प्रैरुता प्रसादननुते महय चिविश्रुता ओिडज्रवराृढा चण्डगोपास्त्र प्रेरुता प्रसादं तननुते महयं चन्द्रघटेति विश्रुता पिण्डच प्रवरारुढा च चण्डकोपास्त्रैर्युता तननुते विश्रुता प्रवरारुढा चण्डकोपास्त्र गैर्युता प्रसादनं तनुते महयम् चरसृता ॐ पिण्डज प्रवरारुढा चरण्डकोपास्त्र प्रसादनं तननुते महयम् चन्द्रघटेति विश्रुता ओज्रवरा चण्डोपास्त्रयुता प्रसादनं तननुते महयम् चन्द्रघटेति वि ृढा चण्डकोपास्त्रैर्युता प्रसादनुते मह्यम् चरण्गेति विश्रुता ॐ पिण्डज्रवरारुढा चण्डकोपास्त्रैर्युता प्रसादं तयनुते महयं चरन्द्रघटेति विश्रुता ॐ पिण्डच्रवरारूढा चरणकोपास्त्रेर्युता प्रसादनं तननुते महयम् चण्चण्डकोपास्त्रैरुता प्रसादं तननुते मह्यम् चण्ड्रगटेति विश्रुता ॐ पिण्डचप्रवरारुडा च चण्डकोपास्त्रैरुता प्रसादं तननुते मह्यम् टेति विश्रुता ॐ पिण्डज प्रवरारुधा चण्डकोपास्त्रकैर्युता प्रसादमतयनुते महयम् चन्द्र घटेति विश्रुता ॐ पिण्डज प्रवरा गोपास्त्रैरुता प्रसादं तननुते महयम् चन्द्रघटेति विश्रुता ओ पिण्डजप्रवरारुढा चोपास्त्र प्रसादं प्रसादनं तननुते चन्द्रघटेति विश्रुता ॐ पिण्डचप्रवरारुणा चण्डकोपास्त्रैर्युता प्रसादनुते मह्यं चन्द्रघटे ृढा चण्डगोपास्त्र प्रसादं तयनुते महयं चरणेते वि श्रुता ॐ पिण्डज प्रवरारुढा चरण्डकोपास्त्र प्रसादं तननुते महयम् चन्द्रघटेति विश्रुता ओ पिण्डजप्रवरारुढा चन्द्रगोपास्त्रैरयुता प्रसादनं तननुते महयम् चन्द्रघटेति वि ृढा चण्डकोपास्त्रैर्युता प्रसादं दयनुते मह्यम् चरण्डगडेति विश्रुता ॐ पिण्डच्रवरारुढा चण्डकोपास्त्रकैर्युता प्रसादं तननुते महयम् चनन्द्रघटेति विश्रुता ॐ पिण्डजप्रवरारुढा चरण्डकोपास्त्रैर्युता प्रसादं तननुते महयम् चनन्द्रघटेति चञ्चण्डकोपास्त्रैरुता प्रसादतरनुते महय च विश्रुता ॐ पिण्डचक्रवरारुडा च चण्डकोपास्त्रैरुता प्रसादं तरनुते महया टेति विश्रुता ॐ पिण्डज्रवराृढा चण्डकोपास्त्रगैर्युता प्रसादनुते महयम् चन्द्र घटेति विश्रुता ॐ पिण्डज गोपास्त्रे प्रसादं तननुते महयम् चन्द्रघटेति विश्रुता